वृद्धे गृहे वृद्धिं स्थानि च जलमादाय चमची पाणी भरी राखो अनेन स्मरणपूर्वकं हरिः ओं वैश्वदेव आयुष्य मंत्र तथा च नांदी शासाख्यन कर्मणाः देवाः प्रियता जड़मुखी अभी हरिः ओं अतः नीराजनम् पश्चात् पुनश्चलमादाय अस्मिन् मानसपाठ कर्मणि अंगीभूतं नवदीन पर्यन्तं कृतं एक चमची जड़ भरी राखो रामचरित मानस पाठाख्यन कर्मणि अंगीभूतं मंडपोपरि ध्वजारोहणं च करिष्ये हरि ओम ध्वजा आत्मा पुष्प ने चोखा राखी ध्वजाजी ने वंदन करी आपो हरि ओम ध्वजदंडाय नमो ओम केतुं कर्णवर्णकेतवे पेशो भर्जा अभेससे समुखद्वीरायथा हरि ओम ध्वजदंडाय नमः पुष्पत्या वधरावी आपो ध्यायो ध्यायामी चिंतयामी ध्वजाजी पर फूल वधावी अने પછી ત્યાં ધજાજી શાસ્ત્રીજી લઈને આવે એટલે બધાય ચાંદલા કરી આપો ધજાજી ઉપર પલાસ બજબજંગા જંગાળ ગાગ્રહ મસ્તકમ રૌદ્ર